अहं चिन्तयामि सम्प्रति आरम्भं कुर्मः। संस्कृतव्याकरण सन्दर्भे केचन महत्त्वपूर्णप्रश्नाः सन्ति। बहूनां तत्र कथनमासीत् महोदय पूर्ववत् मोक् टेस्ट् भवतु इति, किन्तु मोक् टेस्ट् निमित्तम् इदानीं समयः न लभ्यते। यतोहि महाविद्यालयस्य समयः भिन्नम् आसीत्। महाविद्यालये एव तत्र 10 अथवा सार्धदशवादने गत्वा 2 आगमनम् इति आसीत्, किन्तु इदानीं 4 तत्र स्थातव्यम् इति नियमः अभवत्। अतः समयः न लभ्यते। अतः मोक् टेस्ट् इदानीं न सम्भवति, किन्तु मोक् टेस्ट् मध्ये ये प्रश्नाः भवितुम् अर्हन्ति तेषां प्रश्नान् अत्र वयं वीडियो मध्ये चर्चां कुर्मः एव। ये केपि अत्र उपस्थिताः सन्ति तेषां कृते निवेदनमस्ति, भवन्तः कामेण्ट् बाक्स् मध्ये स्वकीयं मतं वदन्तु। भवन्तः विषये इतोपि पठितुम् इच्छन्ति अथवा इतोपि चर्चां कर्तुम् इच्छन्ति। अद्य ये व्याकरणसन्दर्भे प्रश्नाः सन्ति ते प्रश्नाः मुख्यरूपेण अस्माकं पीजीटी भवतु अथवा आरएसटी भवतु उभयत्र आवश्यकता अस्ति एव। आरम्भं कुर्मः। ततः पूर्वं यदि भवन्तः अत्र नूतनाः सन्ति भवन्तः सब्स्क्रैब् इत्यादिकं कर्तुं शक्नुवन्ति। तेन सह भवन्तः यदस्ति अस्माकं इन्स्टाग्राम् चैनल् तत्र भवन्तः सब्स्क्रैब् किं तद् फॉलो कर्तुम् अर्हन्ति। ततः भवन्तः संस्कृतनियुक्तिसम्पर्के सूचनाः प्राप्तुं शक्नुवन्ति। पुनश्च PDF आदिकं प्राप्तुं भवन्तः टेलिग्राम् मध्ये प्रविशन्तु। तर्हि आरम्भं कुर्मः। नमस्ते अलकानन्दजी। ये केपि सन्ति स्वकीयमित्रैः सह अपि शेर् कर्तुमपि शक्नुवन्ति एव। आरम्भं कुर्मः। प्रथमप्रश्नः अस्ति, ये केपि पश्यन्ति एकवारं तत्र स्वयं कामेण्ट् बाक्स् मध्ये अपि उत्तराणि अपि लिखन्तु एव, येन ज्ञानं भवति। कति जनाः पश्यन्ति, सक्रियतां दर्शयन्ति इत्यादि इत्यादि विषये एव। अस्तु, प्रथम प्रश्न अस्ति, कति विभक्तयः सन्ति? अत्यन्त सरलः प्रश्नः अस्ति। कति विभक्तयः सन्ति? सप्तः, चतस्रः, क्षम्यताम् एकं कलमः कुत्र अस्ति? सप्त, चतस्रः, अष्टौ, तिस्रः। न संशयः कस्यचित् अपि मनसि भवेत् एव। अत्र विभक्तीनां संख्या किं भवति? 7 विभक्तयः सन्ति। क्षम्यतां, 7 कुत्र अस्ति? प्रथमा, द्वितीया, तृतीया, चतुर्थी, पञ्चमी, षष्ठी, सप्तमी एवं प्रकारेण 7 विभक्तयः अत्र भवन्ति एव। परवर्ती प्रश्न अस्ति, कति लकाराः सन्ति? कश्चन महत्त्वपूर्ण प्रश्नः भवति एव। बहूनां तत्र प्रश्नः आगच्छति एव। लकारः 5 इति केचन वदन्ति। कति लकाराः सन्ति? 18, 10 अथवा 15 अथवा 20? वदामः शीघ्रं शीघ्रं, किं भवति? सम्यक् एव, येषाम् उत्तरं 10 इति अस्ति। वास्तविकरूपेण संस्कृते अस्माकं 10 लकाराः सन्ति। ते च भवन्ति लट् लकारः, लीट् लकारः, लूट् लकारः, लृट् लकारः, लेट् लकारः, लोट् लकारः, लङ्, लिङ्, लुङ्, लृङ्। इत्युक्ते अकारं, अनन्तरं हर्षै, हर्षौ, रु, एकार, ओकार एवं प्रकारेण ट मध्ये गच्छति। अनन्तरं पुनश्च तथैव आगच्छति उ मध्ये लङ्, अनन्तरं हर्षैकार लिङ्, पुनश्च हर्षोकार लुङ्, अन्तिमे लृङ्। एवं प्रकारेण 10 लकाराः सन्ति। वास्तविकरूपेण अस्माकं किं भवति? व्यवहारदृष्ट्या वयं 5 लकाराणाम् एव व्यवहारं कुर्मः एव। अस्तु, परवर्ती प्रश्नः किम् अस्ति पश्यन्तु। अधोलिखितेषु प्रथमपुरुषस्य प्रयोगः कुत्र भवति इति प्रश्नं करोति एव। अधोलिखितेषु प्रथमपुरुषप्रयोगः कुत्र भवेत्? अहं, त्वं, वृक्षः, वयम् एवं प्रकारेण 4 विकल्पाः सन्ति एव। वदामः अत्र सम्यक् विकल्पः किं भवति? सम्यक् एव अस्ति। उर्मी भगिनी अत्र सम्यक् विकल्पः सम्यक् एव अस्ति। वृक्ष इति प्रथमपुरुषस्य प्रयोगः भवति, संशयः नास्ति। अहमिति एव उत्तमपुरुषे, त्वमिति मध्यमपुरुषे, वयमिति अपि उत्तमपुरुषे, अतः वृक्षे एव अस्ति किं प्रथमपुरुषे प्रयोगः भवति एव। परवर्ती प्रश्नः अस्ति, पश्यामः। प्रारम्भे सरलाः प्रश्नाः सन्ति एव। एतादृश सरलाः प्रश्नान् दृष्टवन्तः न चिन्तयन्तु एवं प्रश्नः सम्पूर्णसत्रे अस्ति वा, अग्रे आगच्छति किञ्चित् कष्टप्रश्नः एव। अस्मदीय उपपदे धातुः कः? अस्मदीय उपपदे धातु किम् अस्ति? क्षम्यतां, पुरुषः। अस्मदीय उपपदे धातोः कः पुरुषः? अस्मदीय इति यत् उपपदम् अस्ति तत्र कस्य पुरुषस्य प्रयोगः भवति? प्रथम, उत्तम, मध्यम, सर्वे। सम्यक् विकल्पः अत्र उत्तम पुरुषस्य प्रयोगः भवति। अस्मत् शब्दे उत्तमपुरुषस्य एव सर्वदा प्रयुक्तः भवति एव। परवर्ती प्रश्नः अस्ति, कश्चन अत्यन्तं महत्त्वपूर्णः प्रश्नः इति भवन्तः चिन्तयन्तु। कदाचित् एतस्मात् सन्दर्भात् प्रश्नाः अपि भवितुम् अर्हन्ति एव। यतोहि इतोपि पूर्वमपि विगतेषु सत्रेषु प्रश्नाः अपि एतस्मात् सन्दर्भात् आसन् एव। ब्रह्म व्याकरणशास्त्रं कस्मै प्रवाच? इन्द्राय, बृहस्पतये,
भारद्वाजाय अथवा ब्राह्मणेभ्य इति प्रश्नमत्र करोति एव। ब्रह्मा व्याकरणं कस्मै प्रवाच, ब्रह्मा व्याकरणं कस्मै वदति इति प्रश्नं करोति एव। सम्यक् एव ब्रह्मा बृहस्पतीनां कृते एव किं करोति, बृहस्पतये एव व्याकरणं वदति एव। एतदर्थम् एकं व्याकरणपरम्परा अस्ति, सप्तम स्लैड् अस्ति, दर्शयामि। एतत् श्लोकम् अद्य प्रातःकाले एतद् तु अहं श्रावितवान् आसम्। क्षणम् एकम्, एतत् स्मरणे स्थापयन्तु। ब्रह्मा प्रारम्भिकसमये बृहस्पतीनां कृते व्याकरणविषये वदति, बृहस्पति इन्द्राय कृते, इन्द्रः भारद्वाजाय, भारद्वाज ऋषीणां कृते, अनन्तरं ब्राह्मणानां कृते। एवं प्रकारेण किम् आसीत्, अस्माकं व्याकरणस्य परम्परा आसीत्। ब्रह्मातः बृहस्पति, बृहस्पतितः इन्द्र, इन्द्रतः भारद्वाज, भारद्वाजतः ऋषि, ऋषितः ब्राह्मण। एवं प्रकारेण व्याकरणस्य परम्परा एका आसीत् एव। क्षणम् एकम्, इतः ज्ञायते एव किम् आसीत् तत्र सम्यक् विकल्पः इति। ब्रह्मा व्याकरणं कस्मै वदति इत्युक्ते बृहस्पतीनां कृते वदति एव। अग्रे बृहस्पति पुनश्च इन्द्राय इन्द्र, भारद्वाजाय भारद्वाज, ब्राह्मणानां कृते एव। परवर्ती प्रश्नः अस्ति, पश्यामः एव। केऽपि पश्यन्ति ते एकवारं नवदशजनाः ये सन्ति एकवारं वीडियो लैक् कुर्वन्ति चेत् किञ्चित् इतोपि आनन्दः आगच्छति एव। अग्रे पश्यामः। षष्ठप्रश्नः किम् अस्ति? षष्ठप्रश्नः अस्ति, देवता शब्दः कस्मिन् लिङ्गे अस्ति इति। कश्चन अत्यंत महत्वपूर्ण प्रश्न अस्ति। देवता इति शब्दः कस्मिन् लिङ्गे आगच्छति? पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे अथवा उभयलिङ्गे इति वदामः। अत्र सम्यक् उत्तरं किं भवति? सम्यक् भगिनी, ऋतुपर्णा भगिनी, जितेन्द्र महोदय, शर्मिष्ठा भगिनी, सर्वेषाम् उत्तरं सम्यक् एव अस्ति। अत्र देवता इति शब्दः कस्मिन् लिङ्गे प्रयुक्ते इत्युक्ते स्त्रीलिङ्गे एव प्रयुक्तं भवति एव। तत् सम्यक् विकल्पः अत्र किं भवति? स्त्रीलिङ्गे इति एव शुद्धम् उत्तरं भवति एव। परवर्ती प्रश्न पश्यन्तु। विधि शब्द, किंचित प्रश्न हिंदी भाषा अस्ति। विधि शब्द किस लिंग में प्रयुक्त होता है इत्युक्ते विधि शब्द कस्मिन् लिंगे प्रयुक्त भवति इति प्रश्नं करोति एव। वदामः अत्र सम्यक् विकल्पः किं भवति? विधि शब्दं वयं कस्मिन् लिंगे प्रयुक्तं कुर्मः इति। ये केऽपि वदन्ति किञ्चित् अत्र प्रश्नसङ्ख्यां लिखित्वापि लिखन्तु, अन्यथा तु न ज्ञायते एव अत्र किम् अस्ति इति। प्रश्न क्रमांक किम् अस्ति इति न ज्ञायते एव। सम्यक् एव विधि शब्द किस लिंग में प्रयुक्त होता है, सप्तम प्रश्न एवं अस्ति एव। एतत् किञ्चित् ध्यानं दातव्यं। विधि इति वास्तविकरूपेण पुल्लिङ्ग शब्दे एव, पुल्लिङ्गे व्यवहारं भवति। एतत् स्मरणे स्थापनीयम् एव। विधि शब्द कस्मिन् लिङ्गे प्रयुक्तं भवति इत्युक्ते पुल्लिङ्गे एव प्रयुक्तं भवति एव। तद्वदेव परवर्ती प्रश्नः अस्ति, अष्टमः प्रश्नः। धीरः, धीरः इति पदं कस्मिन् लिङ्गे प्रयुक्तम् अस्ति? धीरः इति पदं कस्मिन् लिङ्गे प्रयुक्तम् अस्ति? पुल्लिङ्गे, स्त्रीलिङ्गे अथवा नपुंसकलिङ्गे अथवा सर्वलिङ्गे? एवं प्रकारेण चत्वारः विकल्पाः सन्ति एव। धीरः इति शब्दः कस्मिन् लिङ्गे प्रयुक्तं भवति? पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे अथवा सर्वेषु लिङ्गेषु इति वदामः। अत्र सम्यक् रूपेण सम्यक् उत्तरं किं भवति इति। अस्तु, सम्यक् सम्यक्। येषामपि उत्तरं किम् आगच्छति? ए इति आगच्छति। बहूनाम् उत्तरम् अत्र पश्यामि। ए इति आगच्छति। सुजाता, तप, लवली जी, पिंकी जी, सर्वेषाम् उत्तरं। जितेन्द्र जी, श्रीकांत जी, सर्वेषाम् उत्तरम् ए इति अस्ति। सम्यक् उत्तरम् अस्ति। धीरा इति शब्दस्य प्रयुक्तं भवति एव पुल्लिङ्गे एव। अतः स्मरणे स्थापनीयं। धीरा इति शब्दस्य प्रयुक्तः कुत्र भवति इत्युक्ते पुल्लिङ्गे एव प्रयुक्तं भवति एव। परवर्ती अस्ति किंचित शब्दानां विषये सामान्यरूपेण अत्र अधिकाधिक ध्यानं वयं दद्मः। अग्रे इतोपि किंचित कष्टः प्रश्नाः सन्ति एव। कवि का स्त्रीलिंग होगा? स्त्रीलि इत्युक्ते तत् स्त्री प्रत्यय संदर्भात् प्रश्नः भवति। कवि इति शब्दस्य स्त्रीलिंग रूपं किम् इति प्रश्नं करोति एव। कवियत्री, कवियत्री, कवियित्री, कवयित्री अथवा कवियत्री? चत्वारः विकल्पाः सन्ति एव। वदामः सम्यक् उत्तरं किं भवति? सुजाता जी, सुश्री जी, अलकानंदा जी, लवली जी, सर्वेषाम् उत्तरं प्रायः अत्र शी इति आगच्छति एव। कवि इति शब्दस्य स्त्रीलिङ्गं किं भवति इत्युक्ते कवयित्री इति शुद्धं भवति। अत्र ध्यानं दातव्यं। कवि इति शब्दस्य स्त्रीलिङ्गरूपं किं भवति? कवयित्री इति एव शुद्धम् उत्तरं भवति एव। अतः एतत् सर्वं किञ्चित् स्मरणे स्थापयन्तु। केचन अंशान् व्याकरणविभागस्य वदामि। यथा अद्य प्रातःकाले यद् अंशम् अहं श्रावितवान्, 11 यत् सत्रम् आसीत्, तत्र केचन मुख्य अंशाः आसन्। तान् अंशान् पश्यन्तु। स्त्री प्रत्यय इति सन्दर्भम् एकवारं सम्यक् रूपेण पश्यन्तु। पुनश्च
शब्दरूपाणां विषये सामान्यरूपेण पश्यन्तु। यदि एतत् सत्र इत्युक्ते भागत्रयं सम्यक् रूपेण पश्यन्ति सुनिश्चितरूपेण भवन्तः अङ्कत्रयं प्राप्स्यन्ति एव, यतो हि एतस्मात् सन्दर्भात् प्रश्नः सुनिश्चितरूपेण भवन्ति एव। परवर्ती प्रश्नम् आगच्छामः एव इत्युक्ते व्याकरणपरम्परा पुनश्च स्त्रीप्रत्यय एते प्रमुखाः अंशाः सन्ति एव। एतेषु सन्दर्भेषु सर्वदा प्रश्नाः आगच्छन्ति। स्त्रीलिङ्गे कः शब्दः प्रयुज्यते इत्युक्ते अत्र चत्वारः विकल्पाः सन्ति। एतेषु कः शब्दः स्त्रीलिङ्गे एव अधिकाधिकं प्रयुक्तं भवति इति प्रश्नं करोति एव। महिमा, समाधि, विपत्ति अथवा अञ्जलि एवं प्रकारेण चत्वारः तत्र किं भवति विकल्पाः सन्ति एव। महिमा, समाधि, विपत्ति अथवा अञ्जलि इति चत्वारः प्रश्नाः सन्ति एव। सम्यक् अत्र किञ्चित् सर्वेषां बहूनां भिन्नं भिन्नम् उत्तरम् आगच्छति। ए डी बी केवलं सी इति विकल्पं त्यक्त्वा एव अद्यं सर्वम् आगच्छति एव। स्त्रीलिङ्गे कः शब्दः प्रयुज्यते? महिमा, समाधि, विपत्ति अथवा अञ्जलि एवं प्रकारेण चत्वारः विकल्पाः सन्ति एव। सम्यक् प्रायः सर्वेषाम् उत्तराणि आगतानि इति अहं चिन्तयामि एव। ए इति बहूनां कथनमस्ति, डी इति अपि बहूनां कथनमस्ति। अस्तु, अत्र सम्यक् विकल्पः किं भवति? विपत्ति इति एव भवति। परवर्ती प्रश्नं पश्यन्तु। निम्नलिखितेषु किं पदं नपुंसकलिङ्गे अस्ति? चत्वारः विकल्पाः सन्ति। तेषु निम्नलिखितेषु किं पदं नपुंसकलिङ्गे अस्ति? ये केपि पश्यन्ति एकवारं ते वीडियो लैक् कुर्वन्ति चेत् किञ्चित् आनन्दः आगच्छति। 25 जनाः पश्यन्ति किन्तु दुःखस्य विषयः भवति केवलं 8 जनाः सन्ति। प्रश्नं पश्यन्ति एकवारं पुनः एव। किम् अत्र वदति? निम्नलिखिते किं नपुंसकलिङ्गे अस्ति? गुणः, मृगः, तपः, विद्या। विद्या तु ज्ञायते एव स्त्रीलिङ्गशब्दम् इति। अत्र प्रश्नं करोति एव नपुंसकलिङ्गयुक्तं पदं किम् इति। सम्यक् मृगः अस्ति एव, पुल्लिङ्गवाचकशब्दः अस्ति। विद्या स्त्रीलिङ्गशब्दः अस्ति। गुणः अपि पुल्लिङ्गः भवति, अतः सम्यक् विकल्पः अस्ति तपः इति। अतः सम्यक् विकल्पः भवति किं? निम्नलिखिते किं पदं नपुंसकलिङ्गे? तपः इति पदमेव किं भवति? नपुंसकलिङ्गे अस्ति एव। क्षणं, परवर्ती प्रश्नः अस्ति। व्याकरणशास्त्रस्य प्रथमप्रवक्ता कः? अद्य प्रातःकाले एतस्सु विषयेषु चर्चा आसीत् एव। इदानीं पुनश्च एव तत्सन्दर्भे प्रश्नाः सन्ति एव। व्याकरणशास्त्रस्य प्रथमप्रवक्ता कः? ब्रह्मा, इन्द्रः, बृहस्पतिः अथवा पाणिनि एवं प्रकारेण चत्वारः विकल्पाः सन्ति एव। व्याकरणशास्त्रस्य प्रथमप्रवक्ता कः इति सम्यक् एव। येषामपि विकल्पः किमस्ति? ए इति अस्ति। तेषाम् उत्तरं सम्यक् एव अस्ति, यतोहि सत्रस्य प्रारम्भे एव अहम् उक्तवान् एव किं ब्रह्मा एव प्रारम्भिकसमये व्याकरणं वदति, परवर्ती समये सा परम्परा चलति। एकवारं पुनश्च श्लोकं दर्शयामि। स्लैड् 14 अस्ति अग्रे। एकवारं पुनश्च दर्शयामि, तद् भवन्तः स्मरणे स्थापयन्तु। एतत् तु बहु इम्पोर्टेण्ट् भवति एव। ब्रह्मा बृहस्पतीनां कृते वदति, अग्रे बृहस्पति इन्द्राय वदति, इन्द्रः भारद्वाजस्य कृते वदति, भरद्वाज ऋषीणां कृते अग्रे ब्राह्मणाः अवगच्छन्ति व्याकरणम्। एवं प्रकारेण व्याकरणस्य परम्परा भवति। पुनरेकवारं स्मरणे स्थापयन्तु। बृहस्पति ब्रह्मातः बृहस्पति, बृहस्पतितः इन्द्रः, इन्द्रतः भरद्वाज, भरद्वाजतः ऋषि, ऋषितः ब्राह्मण। एवं प्रकारेण अग्रे व्याकरणपरम्परा प्रचलति एव। अतः एतत् स्मरणे स्थापयन्तु। अत्यन्त महत्वपूर्णं भवति। कदाचित् एतस्मात् सन्दर्भात् प्रश्नाः भविष्यन्ति एव, निश्चयेन भविष्यन्ति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। क्षणं, कः पतञ्जलिः? कः पतञ्जलि इति प्रश्नं करोति कश्चन। रामदेव इति न लिखतु, पतञ्जलि कः इति अत्र विकल्पः अस्ति। सामान्य यदि एतत् प्रश्नं यदि वयं गत्वा कुत्रचित् पृच्छामः चेत् कश्चन एवमपि वदिष्यति रामदेव इति। कः पतञ्जलि? सूत्रकारः, वार्तिककारः। क्षणमेकं, कोलमः कुत्र अस्ति? सूत्रकारः, वार्तिककारः, भाष्यकारः अथवा प्रक्रियाकारः? वदामः सम्यक् विकल्पः किम् अस्ति? सम्यक् एव अस्ति, बहूनाम् उत्तरमेव तत्र सी विकल्पः एव। क्षणं, सी विकल्पः एव शुद्धं भवति। अत्र भाष्यकारः भवति पतञ्जलि, तस्यैव महाभाष्ये एव प्रसिद्धम् अस्ति। तत्र भाष्या अग्रे सूत्रकारः कः अस्ति इति वदामः शीघ्रं। संस्कृत व्याकरणे सूत्रकारः कः भवति इति एकवारं वदामः। अग्रे वार्तिककारः कः भवति तदपि वदन्तु एव। शीघ्रं किञ्चित् वदामः। सम्यक् एव सूत्रकारः पाणिनि। अग्रे वार्तिककारः कः अस्ति वदामः।
क्षणं शुचिचन्द्र इति 14 नास्ति, प्रश्नपत्रे 13 एव अस्ति। हा, पाणिनि तु सूत्रकारः अस्ति। अग्रे वद, वार्तिककारः कः अस्ति? सम्यक् एव, वार्तिककारः कात्यायनी एव। एतत् मुनित्रयमिति अपि प्रसिद्धं भवति। किञ्चित् एतदपि स्मरणे स्थापयामः। मुनित्रयमिति कदाचित् प्रश्नः आगच्छति, के मुनित्रयम् इति? इत्युक्ते पाणिनि, पतञ्जलि, कार्तेयन, एते त्रये भवति मुनित्रयम्। अग्रे तदपि चर्चां कुर्मः, तादृशाः प्रश्नाः सन्ति एव। मुनित्रयमिति नाम्ना प्रसिद्धाः, मुनित्रयं नाम्ना एतेषु कः प्रसिद्धः इति प्रश्नं करोति एव। मुनित्रयं नाम्ना पाणिनि, पतञ्जलि अथवा याज्ञवल्क्यः, अथवा अत्रि, पाणिनि, नारदः, अथवा पतञ्जलि, वररुचि, कण्वः, अथवा पाणिनि, पतञ्जलि, वररुचयः इति वदामः। अत्र सम्यक् विकल्पः किं भवति? मुनित्रयं नाम्ना के प्रसिद्धाः सन्ति इति। सम्यक् सम्यक्, बहूनाम् उत्तरं सम्यक् अस्ति। 14 प्रश्नस्य पाणिनि, पतञ्जलि, वररुचि एव अस्माकं मुनित्रयं नाम्ना प्रसिद्धाः सन्ति। परवर्ती प्रश्नं पश्यामः। 15 प्रश्नः, पाणिनेः अवार्चिनः आचार्यः कः? एतदपि कश्चन अत्यन्तं महत्त्वपूर्णः प्रश्नः भवति। कदाचित् अपि प्रश्नः एतादृशः अपि आगच्छति। पाणिनिसम्पर्के, व्याकरणसम्पर्के चर्चां कुर्मः, अतः एतादृशः प्रश्नः अपि स्थापयामि अहं। पाणिनेः अवार्चिनीयः आचार्यः कः अस्ति? स्फोटायनः, पतञ्जलिः, शाकटायनः अथवा सेनकः? किञ्चित् विचिन्त्य वदामः अत्र सम्यक् विकल्पः किं भवति इति। पाणिनेः अवार्चनीयः आचार्यः कः इति प्रश्नं करोति एव। सम्यक् एव, पाणिनेः अवार्चनीयः आचार्यः कः इत्युक्ते अत्र भवति शाकटायनः इति एव तत्र सम्यक् विकल्पः भवति एव। सम्यक् एव अस्ति। परवर्ती प्रश्नं पश्यामः एव। नागेश्वरस्य पितुः नाम किम् इति प्रश्नं करोति। परवर्ती प्रश्नः, नागेश्वरस्य पितुः नाम किम् इति प्रश्नं करोति। वदामः सम्यक् विकल्पः किं भवति इति। हाँ, शीघ्रं शीघ्रं वदामः। कौण्डभट्टः, रङ्गोजितभट्टः, अथवा कुमारिलभट्टः, अथवा शिवभट्टः, एवं प्रकारेण 4 विकल्पाः सन्ति एव। ये केऽपि उत्तराणि अत्र वदन्ति, किञ्चित् अत्र ध्यानेन सह वदन्तु। किं भवति, संख्यां यदि प्रश्नस्य न लिखन्ति ते तेन न ज्ञायते एव भवन्तः किम् उत्तरं वदन्ति इति। सम्यक् एव, नागेश्वरस्य पितुः नाम किम् इत्युक्ते तत्र सम्यक् विकल्पः भवति एव। कुमारिलभट्ट एव तस्य पितुः नाम भवति एव। परवर्ती अस्ति प्रश्नः, लोप आगम वर्ण विकारज्ञः कः? लोप आगम वर्ण विकारज्ञः कः? वैयाकरणः, न्यायिकः, मीमांसकः अथवा साहित्यिकः? लोप आगम वर्ण विकारज्ञः कः? वैयाकरणः, न्यायिकः अथवा मीमांसकः अथवा साहित्यिकः? 4 विकल्पाः सन्ति एव। शीघ्रं शीघ्रं, नास्ति संशयः अत्रैव। पश्यन्तु, प्रश्ने एव उत्तरं निहितमस्ति। यथा लोपः, आगमः, वर्णः, एते विषये कुत्र निहितं भवति? व्याकरणे भवन्ति, अतः सम्यक् विकल्पः व्याकरणम् इति। परवर्ती प्रश्नं पश्यामः एव। इदानीम् अपि एकं लघु मोक् टेस्ट् इत्यस्य कार्यमपि चलति। कदाचित् सम्भवति चेत् तत्र 7 अपि एकम् आवली एव मोक् टेस्ट् प्रेषयिष्यामि, तत्र भवन्तः भागं ग्रहीतुम् अर्हन्ति एव। परवर्ती प्रश्नः अस्ति, कः पाणिनेः पूर्ववर्ती वैयाकरणः? आपिसलि, भोपदेवः, वासुदेवदीक्षितः अथवा चन्द्रगौमी इति प्रश्नं करोति एव। प्रश्नं करोति, कः पाणिनेः पूर्ववर्ती वैयाकरणज्ञः इति प्रश्नं करोति एव। आपिसलि अथवा भोपदेवः अथवा वासुदेवदीक्षितः अथवा चन्द्रगौमी इति प्रश्नं करोति एव। शीघ्रं शीघ्रं वदामः अत्र किं सम्यक् उत्तरं भवति। कः पाणिनेः पूर्ववर्ती वैयाकरणः इति। एकवारम् एतस्यापि अहं तद् यद् आवली भवति तदपि अहं प्रेषयामि, यत् पाणिनेः विषये, पाणिनेः पूर्ववर्ती वैयाकरणज्ञाः के आसन्, पाणिनेः परवर्ती वैयाकरणज्ञाः के आसन्, एतेषां विषये अग्रे अपि चर्चां कुर्मः एव।